मण्डलम तुण्डीरमण्डल वर्णनम् आरभ्यते। तुण्डीरमण्डलं नाम काञ्चीमण्डलम् इति। सर्वतः तुण्डीरमण्डलम् अवलोकयन् सहर्षातिरेकम् आनन्देन पश्यति। कुतः इत्युक्ते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति कथा अस्ति। अतः त्वं देशं वर्णयितुम् आरभते। इदं वयस्य स्फुटमस्य तुण्डीरमण्डलस्य पश्यतु भवान् पावनत्वं रमणीयत्वं रमणीयत्वं पावनत्वं नाम परमपवित्रत्वम् एवं रमणीयता च पश्यतु इति। किं तीरे तीरे स्फुरति सरिताम् अग्रहारोऽत्र भूयात् अग्र्यो वर्गो धरणिमरुताम् अग्रहारे अग्रहारे वर्गे वर्गे धरणिमरुताम् वर्धते साधु यज्ञः यज्ञे यज्ञे श्रवणसुभगः स्तोत्रशस्त्रानुघोषः। अत्र पश्यन्तु तीरे तीरे अग्र्यो अग्र्यो इत्यादि वर्गे वर्गे यज्ञे यज्ञे इति तत्र स्फुटानुप्रासः इति वर्णते। किं सरितां सरित नाम बाहानदी तीरे महानद्यां अत्र अस्मिन् तीरे अत्र तीरे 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 तेन प्रत्येकस्मिन् तीरे अपि किमस्ति भूयान् बहवः अग्रहारः स्फुरति अग्रहारः प्रकाशते। नाम प्रत्येकस्मिन् तत्र वयं जानीमः काञ्चीपुर बाहुनदी क्षेत्रे एव तत्र चैयार बाहानदी इत्यादि तत्र इत्यत्र तावत् वयं पश्यामः। दूषिमामण्डूर् मुक्कूर् इत्यादि बहवः तत्र अग्रहाराः वर्तन्ते। अग्रहारे अग्रहारे किमस्ति अग्रहारे अग्र प्रत्यग्रहारम् अग्र्यः अग्र्यः नाम पूजनीयः। धरणिमरुतां नाम ब्राह्मणानां तत्र वृन्दं वर्तते। अग्रहारे अग्रहारे ते वर्तन्ते। एवं वर्गे वर्गे प्रत्येकस्मिन्नपि वर्गे तत्र यज्ञः ज्योतिष्ठोमादि साधु यज्ञं तत्र तत्र वर्धते। एवं यज्ञे यज्ञे प्रत्येकस्मिन्नपि यज्ञे तावत् श्रवणसुभगः श्रोतुं मधुरतमं यद् स्तोत्रशस्त्राणां मन्त्रविषयाणां पाठः श्रूयते। अनेन किं लभ्यते? तुण्डीरमण्डले तावत् सर्वेषु अपि ग्रामे अग्रहारेषु ब्राह्मणाः नित्ययज्ञागादि अनुष्ठानं कुर्वन्तः सन्ति इति उच्यते। अवगतं वा? अवगतं स्वामी। किञ्च तुण्डीरमण्डलनिवासिषु दुग्ध सिन्धु डिण्डीरगण्डनिभकीर्तिषु पण्डितेषु आप्यायमानमखिलैरभिगीतमेतद् रोचेदधूतदुरितं चरितं न कस्मै। तुण्डीरमण्डलनिवासिषु तुण्डीरमण्डले नाम वेदं वल्लार्களை கொண்டு விண்ணோர் திருப்பாதம் பணிந்து इति द्राविडगाथायां वर्तते। तादृशरूपेण तुण्डीरमण्डले ये निवासं कुर्वन्ति तेषां दुग्धसिन्धुः दुग्धं नाम क्षीरं, सिन्धुः नाम समुद्रं। क्षीरसमुद्रे डिण्डीरखण्डैः नाम फेणं तादृशरूपेण कीर्तिः पण्डितेषु प्रायः कवयः कीर्तिवर्णनावसरे शुक्लरूपं वर्णयन्ति। तादृश कीर्तिषु पण्डितेषु आप्यायमानमखिलैः व्यापृतं व्याप्यवर्तं वर्तते क्रियमाणम् अखिलैः अभिगीतमेतत्। ते किं कुर्वन्ति? अखिलैः वेदशास्त्रपुराणादि ग्रन्थैः अभिगीतं दुरितं
दूतदुरितं नाशितं तत्र पापं दूतदुरितं कस्मै चरितं कस्मै न रोचते के न वाञ्छन्ति सर्वेषामपि रोचते इति रुचिकरं वर्तते इति तात्पर्यं किं तत्र ये तावत् तुण्डीरमण्डले निवसन्ति तेषां तावत् क्षीराब्दो विद्यमान फेनमिव श्वेतवर्णकीर्तिः वर्तते अतः तैः तादृशपण्डितैः वेदशास्त्रपुराणादि ग्रन्थैः अनिन्दितं प्रक्षालितमस्ति इति वर्ण्यते एकक्षणम् एकक्षणं हलो अदे एतादृश सत्कर्म वर्तते एतादृश कर्म सत्कर्म विशिष्टं क्षेत्रं को वा न वाञ्छति इति पृच्छति इदानीं कृशाणुः वदति हन्त एतस्मिन् अन्तिमयुगे नाम कलियुगे तावत् अध्वर्कर्माचरणम् अमीषां चरितानि कथमिव रोचेरन् गोविदेभ्यः प्रत्येकस्यापि युगस्य एकः धर्मः वर्तते कलियुगे तावत् नाम संकीर्तनमेव खलु श्रेष्ठं भवति परन्तु अस्मिन् यज्ञकर्म कुर्वन्तः वर्तन्ते तेषां बुधानां को वा कलौ यज्ञकर्म निषिद्धमस्ति खलु तेन भवान् कथं तेषां विषये भवान् वदति प्रशंसां करोति इति पृच्छति न ऋत्विक् सम्पत्तिः न च कुशलता यष्टुरणघा न च द्रव्यं शुद्धं न च हृदशुद्धिः कलियुगे प्रसिद्धिं काङ्क्षन्तः परिमितधनं हन्तकृपणा वृथा पश्वालम्भं विदधति तथापि क्षितिशुराः स्वामिन् प्रत्येकस्यापि युगस्य एकः तत्र धर्मः वर्तते सः धर्मः कः इत्युक्ते कलियुगे ऋत्विक् सम्पत्तिः ऋत्विक् यज्ञयागादि अनुष्ठान सम्पत्तिः सुलभं न भवति कुतः अस्तु सुलभः अस्ति इति वदामश्चेत् यष्टुः अनघा कुशलता नास्ति यष्टुः यः यागं यजमानः अस्ति तस्य निर्मल निपुणता नास्ति अस्तु निर्मलता कुशलता नास्ति न च द्रव्यं शुद्धं सम्पादितं धनं द्रव्यम् अति शुद्धं नास्ति दोषपरिपूर्णं द्रव्यमस्ति यदा भगवद्गीतायां कृष्णेन उक्तम् अस्ति खलु दम्भासूयादियुक्तम् अस्ति एवं कुशलद्रव्यं न शुद्धम् अथवा न च हृदये शुद्धिः हृदयेपि शुद्धिः नास्ति तथापि किं कुर्वन्ति प्रसिद्धिं काङ्क्षन्तः अत्र अहं यज्ञं करोमि अहं दीक्षितः स्वयं निन्दति स्वामी अयं कविः स्वयं तावत् यागकर्ता अस्ति तथापि स्वं निन्दति इतिवत् वर्णयति अत्र अहं दीक्षितः अहं तीवत् सोमयाजी अहम् अध्वर्युः इत्यादि एतावत् प्रसिद्धिं वाञ्छन्ति कृपणाः नाम अतीव अल्पधनम् अल्पद्रव्य साध्यं क्षितिशुराः इत्युक्ते भूसुराः ब्राह्मणाः तेषां परिमितधनं पश्वालम्बनं विदधति नाम सम्यक् ऋत्विकादि सम्पत्तिर्नास्ति चेत् यज्ञीयमेषादि आलम्बनं कुर्वन्त्येव अतः एतादृश खेदयुक्तं कलियुगं वर्तते अत्र कलियुगस्य
प्रभावः अपि अत्र वर्ण्यते कलियुगे यज्ञादि अनुष्ठानं न समीचीनम् इत्यपि अत्र वर्णयति कविः न ऋत्विक् सम्पत्तिः न च कुशलता यट्टुरणघा न च द्रव्यं शुद्धं न च हृदय शुद्धिः कलियुगे प्रसिद्धिं काङ्क्षन्तः परिमितधनं हन्तकृपणा वृथा पश्वालम्बं विदधति तथापि क्षितिसुराः कलियुगे यज्ञयागादि अनुष्ठानं वृथा भवति तादृश अनुष्ठानं भवान् अतीव प्रशंसति वा इति पृच्छति इदानीं एतत् प्रसिद्धं श्लोकम् इदानीं सौजं नाचरितं यदावधि कलौ शक्ता द्विजा किञ्चते एकल्वाचमनप्लवाधिनियमाः तान् स्मर्तुमप्यक्षमाः क्वामीषां पुनरग्निहोत्रनियमः वेटेरुनुष्ठानधीः क्वाग्निष्टोममुखाः मकाः शपसुखाः पत्यग्निजित्यादुषाम् तत्र कलियुगे तावत् द्विजाः नाम द्विजाः ब्राह्मणाः तावत् यथाविधि शौचम् आचरितुं न शक्ताः तत्र शौचं मृत्युजलादिना शरीरशुद्धिं तावत् कर्तुं न शक्नुवन्ति न शक्ताः भवन्ति एवम् आचमन आप्लावद नियमाः शास्त्रविधिम् अनतिक्रम्यैव तत्र आचमनं कुर्वन्ति स्नानादिकं कुर्वन्ति एवं स्वाध्यायः अपि स्ववेदाध्ययनमपि एवमेव कुर्वन्ति आचमनादि नियमाः तान् स्मर्तुमपि अक्षमाः स्वामी वेदे उक्तरीत्या अहम् आचमनं करोमि वेदोक्तरीत्या अहं स्नानं करोमि इत्यादिकं स्मर्तुमपि न शक्यते स्मरणमेव न शक्यते इत्युक्ते आचरणं कथं सर्वदा असमर्थाः इति अस्तु तथापि अमीषाम् एतादृशानां ब्राह्मणानां पुनः अग्निहोत्रनियमः कुत्र भवति नाम आचमनमेव कर्तुम् असमर्थाः आचमनमेव कर्तुं स्नानादिकं कर्तुमेव असमर्थाः कथम् अग्निहोत्रादिकं कर्म कर्तुं प्रभवन्ति इष्टेके अनुष्ठानधीः यागानुष्ठानं कथं भवितुमर्हति एवं पश्वालम्बनं पशुभिः सहितः पशुवधः अग्निहो ज्योतिष्ठहोमेन स्वर्गकामो यजेत इत्यादि यागः कथं कर्तुं शक्यते तादृश अग्नेः चयनम् अग्निचिताः चयनजतं चिन्वीता इति वेदमस्ति एवं तादृश सर्वं भवितुमर्हति अतः एतत् सर्वं दुर्लभं नाम कलियुगे यदावधि शौचम् आचरितुं न शक्यते आचमन स्नानादिकं कर्तुं न शक्यते तादृशं स्मर्तुमेव अशक्ताः कथम् अग्निहोत्रादिकम् अनुष्ठानं कुर्वन्ति होम अनुष्ठान अग्निस्वामीय पशु आलम्बनं कथं कुर्वन्ति अग्निचयनं कथं कुर्वन्ति एतत् सर्वं न कर्तुं शक्यते खलु इति प्रश्नं करोति समाधानं विश्वावसु वदति ए स्थूलमनीष मृषा किमिति भाषसे मृषा इत्युक्ते मिथ्या भाषसे भवान् इति अत्र अयं श्लोकः श्वः पश्यामः